ईश्वराय नमः। अतस्तव चिन्तामणि सप्तादशश्लोकः। वाङ्मनः कायकर्माणि विनियोज्य त्वयि प्रभो त्वन्मयि भूय निर्द्वन्द्वाः कच्चित् स्यामापि कर्हिचित्। वाङ्मनः कायकर्माणि विनियोज्य त्वयि प्रभो त्वन्मयि भूय निर्द्वन्द्वाः कच्चित् स्यामापि कर्हिचित्। अन्वयः एवमस्ति। हे प्रभो, वाङ्मनः कायकर्माणि त्वयि विनियोज्य त्वन्मयि भूय वयं निर्द्वन्द्वाः कर्हिचित् कच्चित् अपि स्याम। समासः व्याकरणञ्च। वाङ्मनः कायकर्माणि वाक्च मनश्च कायश्च इति वाङ्मनः कायाः इतरेतरद्वन्द्वः समासः। तेषां कर्माणि वाङ्मनः कायकर्माणि त्वन्मयि भूय त्वन्मयाः भूत्वा इति त्वन्मयि भूय यत् त्वं नास्ति तत् यदा त्वं भवति तदस्ति त्वन्मयि भूय। अत्र च्वी प्रत्ययः अस्ति, ततः भू धातोः ल्यप् प्रत्ययः अस्ति। यत् पूर्वं त्वन्मयं नासीत् तत् त्वन्मयं कृत्वा इति आशयः। निर्द्वन्द्वाः निर्गतानि द्वन्द्वानि येभ्यः ते। एतद् बहुव्रीहिः समासः। कच्चित् इदमेकम् अव्ययमस्ति यस्य अर्थः अस्ति प्रश्नः अथवा इच्छा आकाङ्क्षां प्रकटयति। स्याम वयं भवेम विधिलिङ्गलकारः उत्तमपुरुषबहुवचनं। पदार्थाः एवं सन्ति। अस्मिन् श्लोके त्रिकरणसमर्पणस्य अद्वैतस्थितिः वर्णिता अस्ति। वाङ्मनः कायकर्माणि। क्षेमराजः अस्य स्पष्टीकरणं करोति। वदन्तः वाचा, कल्पयन्तः मनसा, कुर्वाणाः वा कायेन शरीरेण अस्माकं सर्वाणि कर्माणि। वयं वाचा वदन्तः, मनसा कल्पयन्तः, कायेन सर्वाणि कर्माणि कुर्वाणाः इति आशयः। त्वयि विनियोज्य त्वय्येव नियोजयित्वा समर्प्य, अर्थात् वयं यत् किमपि कुर्मः तत्सर्वं त्वन्मयमेव भावयन्तः इदं सर्वं शिवस्य एव विमर्शः अस्ति इति मत्वा त्वन्मयि भूय भवता सह एकाकारं भूत्वा पूर्णतया शिवस्वरूपं प्राप्य निर्द्वन्द्वाः द्वन्द्वरहिताः। क्षेमराजः अस्य अर्थद्वयं वदति। गलितभेदाः अद्वैतदृष्ट्या अहम् इदम् इति यः भेदः अस्ति तस्य गलनं नाशः। सुखदुःखादि सर्वद्वन्द्व अनभिभूताः लौकिकदृष्ट्या सुखं दुःखं लाभहानिः मान अपमानम् इत्यादिभिः द्वन्द्वैः ये अपराजिताः अनभिभूताः ते सुखदुःखादि सर्वद्वन्द्व अनभिभूताः। कर्हिचित् नाम कदाचित्, कस्मिन् काले जन्मनि वा, कच्चित् अपि स्याम किम् ईदृशं भविष्यति। इदं स्तोत्रकारस्य आर्द्रहृदयस्य प्रार्थना अस्ति। हे नाथ, किं कदाचित् एतादृशं सौभाग्यं प्राप्स्यामः, लभामहे। प्रत्यभिज्ञारहस्यं। शैवदर्शने कर्मसन्न्यासस्य सर्वेषां कर्मणां त्यागस्य उपदेशः नास्ति। अत्र शरीरस्य मनसः वाचः च कर्माणि त्यक्तव्यानि न सन्ति, अपि तु तानि सर्वाणि कर्माणि शिवे विनियोजनीयानि सन्ति। यदा साधकः यत्किमपि वदति, यत्किमपि चिन्तयति, यत्किमपि करोति तत्सर्वं शिवस्य एव क्रीडा अस्ति इति भावयति, तदा सः स्वतः एव तन्मयः शिवस्वरूपः भवति। यदा सः शिवमयः भवति तदा तस्य कृते संसारे किमपि अन्यत् द्वितीयं न अवशिष्यते। यत्र द्वितीयं नास्ति तत्र द्वन्द्वं सुखदुःखादि कथं भवितुमर्हति। अतः सः निर्द्वन्द्वः जायते। मुख्यं तात्पर्यमेवमस्ति। हे प्रभो, मदीयाम् इमां प्रार्थनां शृणोतु। किं मम जीवने कदाचित् तादृशः कश्चन शुभक्षणः आगमिष्यति यदा अहम् इमानि सर्वाणि शारीरिकानि मानसिकानि वाचिकानि च कर्माणि त्वयि एव पूर्णतया समर्प्य
अथवा तानि सर्वाणि त्वमेव करोषि इति मत्वा त्वया सह सर्वथा एकाकारः तन्मयः भवेयम्। किं कदाचित् वयं तादृशीम् अवस्थां प्राप्स्याम यत्र वयं सर्वैः भेदैः तथा च सुखदुःखादिभिः सर्वैः द्वन्द्वैः सर्वथा मुक्ताः भवेम। भावः एतदस्ति, हे नाथ, शीघ्रमेव अस्मभ्यं सा निर्द्वन्द्वा शिवरूपा अवस्था दीयताम्। वाङ्मनःकायकर्माणि विनियोज्य त्वयि प्रभो त्वन्मयि भूय निर्द्वन्द्वाः कच्चित् स्यामापि कर्हिचित्। ईश्वराय नमः।